गणेशनामाष्टकं स्तोत्रम्। विष्णुरुवाच गणेशमेकदन्तं च हिरम्बं विघ्ननायकं लम्बोदरं शूर्पकर्णं गजवक्त्रं गुहाग्रजम् नामाष्टार्थं च पुत्रस्य श्रीनुमार्तहरप्रिये स्तोत्राणां सारभूतं च सर्वविघ्नहरं परं ज्ञानार्थवाचको गश्च नश्च निर्वाणवाचकः तयोरीशं परं ब्रह्म गणेशं प्रणमाम्यहम् एकशब्दः प्रधानार्थो दन्तश्च बलवाचकः बलं प्रधानं सर्वस्मादेकदन्तं नमाम्यहम् दीनार्थवाचको हेश्च रम्भः पालकवाचकः दीनानां परिपालकं हिरम्बं प्रणमाम्यहम् विपत्तिवाचको विघ्नो नायकः खण्डनार्थकः विपत्खण्डनकारकं नमामि विघ्ननायकम् विष्णुदैत्यश्च न वैद्यै यस्य लम्बोदरं पुरा पित्रादैत्यश्च विविधैर्यवन्दे लम्बोदरं च तमा शूर्पकारौ च यत्कर्णौ विघ्नवारणकारणौ सम्पदौ ज्ञानरूपौ च शूर्पकर्णं नमाम्यहम् विष्णुप्रसादपुष्पं च यन्मूर्ध्निमुनिदत्तकं तद्गजेन्द्रवक्त्रयुक्तं गजवक्त्रं नमाम्यहम् गुहस्याग्रे च जातोऽयमाविर्भूतो हरालये वन्दे गुहाग्रजं देवं सर्वदेवाग्रपूजितम् एतन्नामाष्टकं दुर्गे नामभिः संयुतं परं पुत्रस्य पश्य वेदे च तदा कोपं तथा कुरु ततो विघ्नाः पलायन्ते वैनते याद यथोरगः गणेश्वरप्रसादेन महाज्ञानी भवेद् ध्रुवम् पुत्रार्थी लभते पुत्रं भार्यार्थी विपुलां स्त्रियं महाजडः कवीन्द्रश्च विद्यावांश्च भवेद् ध्रुवम् विष्णुरुवाच गणेशमेकदन्तं च हिरम्बं विघ्ननायकं लम्बोदरं शूर्पकर्णं गजवक्त्रं गुहाग्रजम् नामाष्टार्थं च पुत्रस्य श्रीनुमार्तहरप्रिये स्तोत्राणां सारभूतं च सर्वविघ्नहरं परं ज्ञानार्थवाचको गश्च नश्च निर्वाणवाचकः तयोरीशं परं ब्रह्म गणेशं प्रणमाम्यहम् एकशब्दः प्रधानार्थो दन्तश्च बलवाचकः बलं प्रधानं सर्वस्मादेकदन्तं नमाम्यहम् दीनार्थवाचको हेश्च रम्भः पालकवाचकः दीनानां परिपालकं हिरम्बं प्रणमाम्यहम् विपत्तिवाचको विघ्नो नायकः खण्डनार्थकः विपत्खण्डनकारकं नमामि विघ्ननायकम् विष्णुदैत्यश्च न वैद्यै यस्य लम्बोदरं पुरा पित्रादैत्यश्च विविधैर्यवन्दे लम्बोदरं च तमा शूर्पकारौ च यत्कर्णौ विघ्नवारणकारणौ सम्पदौ ज्ञानरूपौ च शूर्पकर्णं नमाम्यहम् विष्णुप्रसादपुष्पं च यन्मूर्ध्निमुनिदत्तकं
तद्गजेन्द्रवक्त्रयुक्तं गजवक्त्रं नमाम्यहम् गुहस्याग्रे च जातोऽयमाविर्भूतो हरालये वन्दे गुहाग्रजं देवं सर्वदेवाग्रपूजितम् एतन्नामाष्टकं दुर्गे नामभिः संयुतं परम् पुत्रस्य पस्य वेदे च तदा कोपं तथा कुरु ततो विघ्नाः पलायन्ते वैनते याद यथोरगः गणेश्वरप्रसादेन महाज्ञानी भवेद् ध्रुवम् पुत्रार्थी लभते पुत्रं भार्यार्थी विपुलां स्त्रियं महाजडः कवीन्द्रश्च विद्यावांश्च भवेद् ध्रुवम् विष्णुरुवाच गणेशमेकदन्तं च हिरम्बं विघ्ननायकं लम्बोदरं शूर्पकर्णं गजवक्त्रं गुहाग्रजं नामाष्टार्थं च पुत्रस्य श्रीनुमार्तहरप्रिये स्तोत्राणां सारभूतं च सर्वविघ्नहरं परं ज्ञानार्थवाचको गश्च नश्च निर्वाणवाचकः तयोरीशं परं ब्रह्म गणेशं प्रणमाम्यहम् एकशब्दः प्रधानार्थो दन्तश्च बलवाचकः बलं प्रधानं सर्वस्मादेकदन्तं नमाम्यहम् दीनार्थवाचको हेश्च रम्भः पालकवाचकः दीनानां परिपालकं हिरम्बं प्रणमाम्यहम् विपत्तिवाचको विघ्नो नायकः खण्डनार्थकः विपत्खण्डनकारकं नमामि विघ्ननायकम् विष्णुदैत्यश्च न वैद्यै यस्य लम्बोदरं पुरा पित्रादैत्यश्च विविधैर्यवन्दे लम्बोदरं च तमा शूर्पकारौ च यत्कर्णौ विघ्नवारणकारणौ सम्पदौ ज्ञानरूपौ च शूर्पकर्णं नमाम्यहम् विष्णुप्रसादपुष्पं च यन्मूर्ध्निमुनिदत्तकं तद्गजेन्द्रवक्त्रयुक्तं गजवक्त्रं नमाम्यहम् गुहस्याग्रे च जातोऽयमाविर्भूतो हरालये वन्दे गुहाग्रजं देवं सर्वदेवाग्रपूजितम् एतन्नामाष्टकं दुर्गे नामभिः संयुतं परम् पुत्रस्य पस्य वेदे च तदा कोपं तथा कुरु ततो विघ्नाः पलायन्ते वैनते याद यथोरगः गणेश्वरप्रसादेन महाज्ञानी भवेद् ध्रुवम् पुत्रार्थी लभते पुत्रं भार्यार्थी विपुलां स्त्रियं महाजडः कवीन्द्रश्च विद्यावांश्च भवेद् ध्रुवम् विष्णुरुवाच गणेशमेकदन्तं च हिरम्बं विघ्ननायकं लम्बोदरं शूर्पकर्णं गजवक्त्रं गुहाग्रजं नामाष्टार्थं च पुत्रस्य श्रीनुमार्तहरप्रिये स्तोत्राणां सारभूतं च सर्वविघ्नहरं परं ज्ञानार्थवाचको गश्च नश्च निर्वाणवाचकः तयोरीशं परं ब्रह्म गणेशं प्रणमाम्यहम् एकशब्दः प्रधानार्थो दन्तश्च बलवाचकः बलं प्रधानं सर्वस्मादेकदन्तं नमाम्यहम् दीनार्थवाचको हेश्च रम्भः पालकवाचकः
दीनानां परिपालकं हेरम्बं प्रणमाम्यहम् विपत्तिवाचको विघ्नो नायकः खण्डनार्थकः विपत्खण्डनकारकं नमामि विघ्ननायकम् विष्णुदैत्यश्च न वैद्यै यस्य लम्बोदरं पुरा पित्रादैत्यश्च विविधैर्यवन्दे लम्बोदरं च तमा शूर्पकारौ च यत्कर्णौ विघ्नवारणकारणौ सम्पदौ ज्ञानरूपौ च शूर्पकर्णं नमाम्यहम् विष्णुप्रसादपुष्पं च यन्मूर्ध्निमुनिदत्तकं तद्गजेन्द्रवक्त्रयुक्तं गजवक्त्रं नमाम्यहम् गुहस्याग्रे च जातोऽयमाविर्भूतो हरालये वन्दे गुहाग्रजं देवं सर्वदेवाग्रपूजितम् एतन्नामाष्टकं दुर्गे नामभिः संयुतं परं पुत्रस्य पस्य वेदे च तदा कोपं तथा कुरु ततो विघ्नाः पलायन्ते वैनते याद यथोरगः गणेश्वरप्रसादेन महाज्ञानी भवेद् ध्रुवम् पुत्रार्थी लभते पुत्रं भार्यार्थी विपुलां स्त्रियं महाजडः कवीन्द्रश्च विद्यावांश्च भवेद् ध्रुवम् विष्णुरुवाच गणेशमेकदन्तं च हिरम्बं विघ्ननायकं लम्बोदरं शूर्पकर्णं गजवक्त्रं गुहाग्रजं नामाष्टार्थं च पुत्रस्य श्रीनुमार्तहरप्रिये स्तोत्राणां सारभूतं च सर्वविघ्नहरं परं ज्ञानार्थवाचको गश्च नश्च निर्वाणवाचकः तयोरीशं परं ब्रह्म गणेशं प्रणमाम्यहम् एकशब्दः प्रधानार्थो दन्तश्च बलवाचकः बलं प्रधानं सर्वस्मादेकदन्तं नमाम्यहम् दीनार्थवाचको हेश्च रम्भः पालकवाचकः दीनानां परिपालकं हेरम्बं प्रणमाम्यहम् विपत्तिवाचको विघ्नो नायकः खण्डनार्थकः विपत्खण्डनकारकं नमामि विघ्ननायकम् विष्णुदैत्यश्च न वैद्यै यस्य लम्बोदरं पुरा पित्रादैत्यश्च विविधैर्यवन्दे लम्बोदरं च तमा शूर्पकारौ च यत्कर्णौ विघ्नवारणकारणौ सम्पदौ ज्ञानरूपौ च शूर्पकर्णं नमाम्यहम् विष्णुप्रसादपुष्पं च यन्मूर्ध्निमुनिदत्तकं तद्गजेन्द्रवक्त्रयुक्तं गजवक्त्रं नमाम्यहम् गुहस्याग्रे च जातोऽयमाविर्भूतो हरालये वन्दे गुहाग्रजं देवं सर्वदेवाग्रपूजितम् एतन्नामाष्टकं दुर्गे नामभिः संयुतं परं पुत्रस्य पस्य वेदे च तदा कोपं तथा कुरु ततो विघ्नाः पलायन्ते वैनते याद यथोरगः गणेश्वरप्रसादेन महाज्ञानी भवेद् ध्रुवम् पुत्रार्थी लभते पुत्रं भार्यार्थी विपुलां स्त्रियं महाजडः कवीन्द्रश्च विद्यावांश्च भवेद् ध्रुवम् विष्णुरुवाच गणेशमेकदन्तं च हिरम्बं विघ्ननायकं
लम्बोदरं शूर्पकर्णं गजवक्त्रं गुहाग्रजं नामाष्टार्थं च पुत्रस्य श्रीनुमार्तहरप्रिये स्तोत्राणां सारभूतं च सर्वविघ्नहरं परं ज्ञानार्थवाचको गश्च नश्च निर्वाणवाचकः तयोरीशं परं ब्रह्म गणेशं प्रणमाम्यहम् एकशब्दः प्रधानार्थो दन्तश्च बलवाचकः बलं प्रधानं सर्वस्मादेकदन्तं नमाम्यहम् दीनार्थवाचको हेश्च रम्भः पालकवाचकः दीनानां परिपालकं हिरम्बं प्रणमाम्यहम् विपत्तिवाचको विघ्नो नायकः खण्डनार्थकः विपत्खण्डनकारकं नमामि विघ्ननायकम् विष्णुदैत्यश्च न वैद्यै यस्य लम्बोदरं पुरा पित्रादैत्यश्च विविधैर्यवन्दे लम्बोदरं च तमा शूर्पकारौ च यत्कर्णौ विघ्नवारणकारणौ सम्पदौ ज्ञानरूपौ च शूर्पकर्णं नमाम्यहम् विष्णुप्रसादपुष्पं च यन्मूर्ध्निमुनिदत्तकं तद्गजेन्द्रवक्त्रयुक्तं गजवक्त्रं नमाम्यहम् गुहस्याग्रे च जातोऽयमाविर्भूतो हरालये वन्दे गुहाग्रजं देवं सर्वदेवाग्रपूजितम् एतन्नामाष्टकं दुर्गे नामभिः संयुतं परं पुत्रस्य पश्य वेदे च तदा कोपं तथा कुरु ततो विघ्नाः पलायन्ते वैनते याद यथोरगः गणेश्वरप्रसादेन महाज्ञानी भवेद् ध्रुवम् पुत्रार्थी लभते पुत्रं भार्यार्थी विपुलां स्त्रियं महाजडः कवीन्द्रश्च विद्यावांश्च भवेद् ध्रुवम् विष्णुरुवाच गणेशमेकदन्तं च हिरम्बं विघ्ननायकं लम्बोदरं शूर्पकर्णं गजवक्त्रं गुहाग्रजं नामाष्टार्थं च पुत्रस्य श्रीनुमार्तहरप्रिये स्तोत्राणां सारभूतं च सर्वविघ्नहरं परं ज्ञानार्थवाचको गश्च नश्च निर्वाणवाचकः तयोरीशं परं ब्रह्म गणेशं प्रणमाम्यहम् एकशब्दः प्रधानार्थो दन्तश्च बलवाचकः बलं प्रधानं सर्वस्मादेकदन्तं नमाम्यहम् दीनार्थवाचको हेश्च रम्भः पालकवाचकः दीनानां परिपालकं हिरम्बं प्रणमाम्यहम् विपत्तिवाचको विघ्नो नायकः खण्डनार्थकः विपत्खण्डनकारकं नमामि विघ्ननायकम् विष्णुदैत्यश्च न वैद्यै यस्य लम्बोदरं पुरा पित्रादैत्यश्च विविधैर्यवन्दे लम्बोदरं च तमा शूर्पकारौ च यत्कर्णौ विघ्नवारणकारणौ सम्पदौ ज्ञानरूपौ च शूर्पकर्णं नमाम्यहम् विष्णुप्रसादपुष्पं च यन्मूर्ध्निमुनिदत्तकं तद्गजेन्द्रवक्त्रयुक्तं गजवक्त्रं नमाम्यहम् गुहस्याग्रे च जातोऽयमाविर्भूतो हरालये
वन्दे गुहाग्रजं देवं सर्वदेवाग्रपूजितम् एतन्नामाष्टकं दुर्गे नामभिः संयुतं परं पुत्रस्य पस्य वेदे च तदा कोपं तथा कुरु ततो विघ्नाः पलायन्ते वैनते याद यथोरगः गणेश्वरप्रसादेन महाज्ञानी भवेद् ध्रुवम् पुत्रार्थी लभते पुत्रं भार्यार्थी विपुलां स्त्रियं महाजडः कवीन्द्रश्च विद्यावांश्च भवेद् ध्रुवम् विष्णुरुवाच गणेशमेकदन्तं च हिरम्बं विघ्ननायकं लम्बोदरं शूर्पकर्णं गजवक्त्रं गुहाग्रजं नामाष्टार्थं च पुत्रस्य श्रीनुमार्तहरप्रिये स्तोत्राणां सारभूतं च सर्वविघ्नहरं परं ज्ञानार्थवाचको गश्च नश्च निर्वाणवाचकः तयोरीशं परं ब्रह्म गणेशं प्रणमाम्यहम् एकशब्दः प्रधानार्थो दन्तश्च बलवाचकः बलं प्रधानं सर्वस्मादेकदन्तं नमाम्यहम् दीनार्थवाचको हेश्च रम्भः पालकवाचकः दीनानां परिपालकं हिरम्बं प्रणमाम्यहम् विपत्तिवाचको विघ्नो नायकः खण्डनार्थकः विपत्खण्डनकारकं नमामि विघ्ननायकम् विष्णुदैत्यश्च न वैद्यै यस्य लम्बोदरं पुरा पित्रादैत्यश्च विविधैर्यवन्दे लम्बोदरं च तमा शूर्पकारौ च यत्कर्णौ विघ्नवारणकारणौ सम्पदौ ज्ञानरूपौ च शूर्पकर्णं नमाम्यहम् विष्णुप्रसादपुष्पं च यन्मूर्ध्निमुनिदत्तकं तद्गजेन्द्रवक्त्रयुक्तं गजवक्त्रं नमाम्यहम् गुहस्याग्रे च जातोऽयमाविर्भूतो हरालये वन्दे गुहाग्रजं देवं सर्वदेवाग्रपूजितम् एतन्नामाष्टकं दुर्गे नामभिः संयुतं परं पुत्रस्य पस्य वेदे च तदा कोपं तथा कुरु ततो विघ्नाः पलायन्ते वैनते याद यथोरगः गणेश्वरप्रसादेन महाज्ञानी भवेद् ध्रुवम् पुत्रार्थी लभते पुत्रं भार्यार्थी विपुलां स्त्रियं महाजडः कवीन्द्रश्च विद्यावांश्च भवेद् ध्रुवम् विष्णुरुवाच गणेशमेकदन्तं च हिरम्बं विघ्ननायकं लम्बोदरं शूर्पकर्णं गजवक्त्रं गुहाग्रजं नामाष्टार्थं च पुत्रस्य श्रीनुमार्तहरप्रिये स्तोत्राणां सारभूतं च सर्वविघ्नहरं परं ज्ञानार्थवाचको गश्च नश्च निर्वाणवाचकः तयोरीशं परं ब्रह्म गणेशं प्रणमाम्यहम् एकशब्दः प्रधानार्थो दन्तश्च बलवाचकः बलं प्रधानं सर्वस्मादेकदन्तं नमाम्यहम् दीनार्थवाचको हेश्च रम्भः पालकवाचकः दीनानां परिपालकं हिरम्बं प्रणमाम्यहम् विपत्तिवाचको विघ्नो नायकः खण्डनार्थकः
विपत्खण्डनकारकं नमामि विघ्ननायकम् विष्णुदैत्यश्च न वैद्यै यस्य लम्बोदरं पुरा पित्रादैत्यश्च विविधैर्यवन्दे लम्बोदरं च तमा शूर्पकारौ च यत्कर्णौ विघ्नवारणकारणौ सम्पदौ ज्ञानरूपौ च शूर्पकर्णं नमाम्यहम् विष्णुप्रसादपुष्पं च यन्मूर्ध्निमुनिदत्तकं तद्गजेन्द्रवक्त्रयुक्तं गजवक्त्रं नमाम्यहम् गुहस्याग्रे च जातोऽयमाविर्भूतो हरालये वन्दे गुहाग्रजं देवं सर्वदेवाग्रपूजितम् एतन्नामाष्टकं दुर्गे नामभिः संयुतं परं पुत्रस्य पश्य वेदे च तदा कोपं तथा कुरु ततो विघ्नाः पलायन्ते वैनते याद यथोरगः गणेश्वरप्रसादेन महाज्ञानी भवेद् ध्रुवम् पुत्रार्थी लभते पुत्रं भार्यार्थी विपुलां स्त्रियं महाजडः कवीन्द्रश्च विद्यावांश्च भवेद् ध्रुवम् विष्णुरुवाच गणेशमेकदन्तं च हिरम्बं विघ्ननायकं लम्बोदरं शूर्पकर्णं गजवक्त्रं गुहाग्रजं नामाष्टार्थं च पुत्रस्य श्रीनुमार्तहरप्रिये स्तोत्राणां सारभूतं च सर्वविघ्नहरं परं ज्ञानार्थवाचको गश्च नश्च निर्वाणवाचकः तयोरीशं परं ब्रह्म गणेशं प्रणमाम्यहम् एकशब्दः प्रधानार्थो दन्तश्च बलवाचकः बलं प्रधानं सर्वस्मादेकदन्तं नमाम्यहम् दीनार्थवाचको हेश्च रम्भः पालकवाचकः दीनानां परिपालकं हिरम्बं प्रणमाम्यहम् विपत्तिवाचको विघ्नो नायकः खण्डनार्थकः विपत्खण्डनकारकं नमामि विघ्ननायकम् विष्णुदैत्यश्च न वैद्यै यस्य लम्बोदरं पुरा पित्रादैत्यश्च विविधैर्यवन्दे लम्बोदरं च तमा शूर्पकारौ च यत्कर्णौ विघ्नवारणकारणौ सम्पदौ ज्ञानरूपौ च शूर्पकर्णं नमाम्यहम् विष्णुप्रसादपुष्पं च यन्मूर्ध्निमुनिदत्तकं तद्गजेन्द्रवक्त्रयुक्तं गजवक्त्रं नमाम्यहम् गुहस्याग्रे च जातोऽयमाविर्भूतो हरालये वन्दे गुहाग्रजं देवं सर्वदेवाग्रपूजितम् एतन्नामाष्टकं दुर्गे नामभिः संयुतं परं पुत्रस्य पश्य वेदे च तदा कोपं तथा कुरु ततो विघ्नाः पलायन्ते वैनते याद यथोरगः गणेश्वरप्रसादेन महाज्ञानी भवेद् ध्रुवम् पुत्रार्थी लभते पुत्रं भार्यार्थी विपुलां स्त्रियं महाजडः कवीन्द्रश्च विद्यावांश्च भवेद् ध्रुवम् विष्णुरुवाच गणेशमेकदन्तं च हिरम्बं विघ्ननायकं लम्बोदरं शूर्पकर्णं गजवक्त्रं गुहाग्रजं नामाष्टार्थं च पुत्रस्य श्रीनुमार्तहरप्रिये
स्तोत्राणां सारभूतं च सर्वविघ्नहरं परं ज्ञानार्थवाचको गश्च नश्च निर्वाणवाचकः तयोरीशं परं ब्रह्म गणेशं प्रणमाम्यहम् एकशब्दः प्रधानार्थो दन्तश्च बलवाचकः बलं प्रधानं सर्वस्मादेकदन्तं नमाम्यहम् दीनार्थवाचको हेश्च रम्भः पालकवाचकः दीनानां परिपालकं हिरम्बं प्रणमाम्यहम् विपत्तिवाचको विघ्नो नायकः खण्डनार्थकः विपत्खण्डनकारकं नमामि विघ्ननायकम् विष्णुदैत्यश्च न वैद्यै यस्य लम्बोदरं पुरा पित्रादैत्यश्च विविधैर्यवन्दे लम्बोदरं च तमा शूर्पकारौ च यत्कर्णौ विघ्नवारणकारणौ सम्पदौ ज्ञानरूपौ च शूर्पकर्णं नमाम्यहम् विष्णुप्रसादपुष्पं च यन्मूर्ध्निमुनिदत्तकं तद्गजेन्द्रवक्त्रयुक्तं गजवक्त्रं नमाम्यहम् गुहस्याग्रे च जातोऽयमाविर्भूतो हरालये वन्दे गुहाग्रजं देवं सर्वदेवाग्रपूजितम् एतन्नामाष्टकं दुर्गे नामभिः संयुतं परं पुत्रस्य पश्य वेदे च तदा कोपं तथा कुरु ततो विघ्नाः पलायन्ते वैनते याद यथोरगः गणेश्वरप्रसादेन महाज्ञानी भवेद् ध्रुवम् पुत्रार्थी लभते पुत्रं भार्यार्थी विपुलां स्त्रियं महाजडः कवीन्द्रश्च विद्यावांश्च भवेद् ध्रुवम्।